अथ श्री वरदवल्लभा स्तोत्रम्। कान्तस्ते पुरुषोत्तमः फणिपतिः शय्यासनं वाहनं वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजः सदयितस्त्वदासदासी गणः श्रीरित्येव च नामते भगवती ब्रूमः कथं त्वां वयं यस्यास्ते महिमानमात्मन इव तद्वल्लभोऽपि प्रभुर्नालं मातुमि यत्तया निरवधिं नित्यानुकूलं स्वतः तां त्वां दास इति प्रपन्न इति च स्तोष्याम्यहं निर्भयो लोकैकेश्वरि लोकनाथदयिते दान्ते दयान्ते विदन् ईशत्वत्करुणानिरीक्षणसुधा सन्दुक्षणाद्रक्षते नष्टं प्राक्तदलावतस्त्रिभुवनं सम्प्रत्यनन्तोदयम् श्रेयो न ह्यरविन्दलोचनमनः कान्ताप्रसादाद्रिते संसृत्यक्षरवैष्णवाद्वसुनृणां सम्भाव्यते कर्हि चेत् शान्तानन्तमहाविभूतिपरमं यद्ब्रह्मरूपं हरेर्मूर्तं ब्रह्म ततोऽपि यत्प्रियतरं रूपं यदत्यद्भुतं यान्यन्यानि यथा सुखं विहरतो रूपाणि सर्वाणि तान्याहुस्वैरनुरूपरूपविभवैर्गाढोपगूढानि ते आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीशेत्रीं वन्दे वरदवल्लभाम्।